शिक्षाशास्त्रे द्वितीयवर्षस्य पञ्चमपत्रस्य मानवाधिकारशिक्षा इत्यस्य द्वितीयपरिचर्चायाम् अद्य अहं सर्वेषामपि अध्येतॄणां स्वागतं करोमि। अद्य अस्माभिः मानवाधिकाराणाम् आवश्यकतायाः सन्दर्भे परिचर्चा करिष्यते। ह्यः वस्तुतः मानवाधिकाराणां सम्प्रत्ययस्य सन्दर्भे अस्माभिः परिचर्चा कृता आसीत्। तत्र अस्माभिः ज्ञातं यत् मानवत्वेन केवलं जन्मग्रहणादेव ये अधिकाराः मानवेभ्यः मिलन्ति ते सर्वेपि अधिकाराः मानवाधिकारत्वेन परिभाषिताः भवन्ति। एतैः अधिकारैः एव मानवः समाजे आत्मनः उपस्थापनं समानरीत्या कर्तुं पारयति। यतोहि मानवाधिकाराः एव सर्वेभ्यः समानतां प्रददति। यदि मानवाधिकाराः न भवेयुः चेत् सामाजिक आर्थिकस्थित्या समाजे ये समानाः न सन्ति तेषु कदाचित् मानवताधर्म एव न परिलक्ष्येत। यतोहि ये उत्कृष्टाः सन्ति इत्युक्ते आभिजात्यवर्गेण समागच्छन्ति ते कदाचित् निम्नवर्गीयेभ्यः इत्युक्ते सामाजिक आर्थिक स्थितिः येषां निम्नतमा वर्तते तान् मानवत्वेन न स्वीकुर्युः न परिगणेयुः। अतः मानवाधिकाराणां महती आवश्यकता वर्तते। अद्य अस्माभिः मानवाधिकाराणाम् आवश्यकतायाः सन्दर्भे एव परिचर्चा क्रियते। जीवने यथा मौलिक अधिकाराः संविधानेन प्रदत्ताः सन्ति। मौलिक अधिकाराः इत्युक्ते सर्वेभ्यः अपि विश्वस्य जनेभ्यः समानरूपेण मूलरूपेण ये अधिकाराः सम्प्राप्ताः सन्ति ते मौलिक अधिकाराः। ततः किञ्चित् पृथक्तां निर्वहन्ति मानवाधिकाराः। इत्युक्ते मानवाधिकाराः ते भवन्ति ये मानवत्वेन जन्मसंग्रहणानन्तरमेव सम्प्राप्ताः सन्ति। इत्युक्ते कश्चन मानवः वर्तते तर्हि मानवस्य प्रकृतिरेव वर्तते। मानवेषु प्रायशः त्रुटेः लक्षणानि भवन्ति। कश्चनपि मानवः यः कार्यं करोति इत्युक्ते यः प्रयासं करोति चेत् त्रुटिः भवत्येव। एकदा एव प्रथमतया कार्यारम्भानन्तरम् अन्तिमं परिणतिं प्राप्नोति त्रुटिः न भवति तादृशाः जनाः विरलाः एव। यः कश्चन कार्यारम्भं करोति कार्यारम्भे पुनः प्रयासं यदा आचरति तर्हि प्रयासस्य प्रक्रियायां त्रुटयः अपि भवन्ति। तेषां त्रुटीनाम् आधारेण यदि जनेभ्यः कार्याणि एव न दीयेत चेत् कदाचित् जनानाम् आवश्यकतायाः पूर्तिरेव न भवेत्। अतः मानवाधिकाराः एव ज्ञापयन्ति यत् एकः मानवः यदा कार्यारम्भं करोति चेत् समस्याः आपतन्ति, त्रुटयः भवन्ति। यदि तस्मै कालः दीयते, यदि तस्मै पुनः अवसरः दीयते चेत् सः त्रुटीन् सम्मार्ज्य पुनः प्रयासं कृत्वा सम्यक्तया कार्यं कर्तुं प्रभवति। कार्यसम्पादने पुनः सः समर्थः भवति। किन्तु यदि एकवारं त्रुटिः सञ्जाता तेनैव कारणेन स्थगितं कुर्मः यत् अग्रे तस्मै कार्यमेव न दीयेत चेत् मानवाधिकारस्य संरक्षणं नैव भवितुम् अर्हति। मानवाधिकाराः एव वदन्ति यत् कश्चनपि मानवः तादृशः नास्ति यस्य जीवने त्रुटयः न समागच्छेयुः, यः त्रुटिं विनैव आजीवनं कार्यं कुर्यात्। अतः मानवाधिकाराणाम् आवश्यकता वर्तते एव। अधुना मानवाधिकाराणाम् आवश्यकतायाः केचन अंशाः सन्ति तान् पश्यामः। अधुना प्रश्नः उदेति यत् मानवाधिकाराणां का आवश्यकता। यदि मानवाधिकाराः न भवेयुः चेत् मानवानां जीवनं न चलितुं शक्नोति किम् चेत् एतस्य उत्तरं समागच्छति यत् मानवेभ्यः जीवनयापनार्थं यथा भोजनस्य, वस्त्रस्य, भवनस्य च आवश्यकता वर्तते तथैव मानवाधिकाराणामपि आवश्यकता विद्यते। इत्युक्ते आधारभूतानि सन्ति भोजनं, वस्त्रं, भवनानि च। जीवनयापनस्य कृते
त्रीणि मूलभूतानि अनिवार्यतानि सन्ति। त्रयः आवश्यकताः तादृशाः सन्ति यत् यस्य अनुपस्थितौ मानवजीवनस्य कल्पना एव न कर्तुं शक्यते। अ, तानि वस्तूनि कानि? प्रथमतया भोजनम् अनिवार्यं। भोजनं विना मानवस्य जीवनं न चलितुं शक्नोति। द्वितीयं किं? वस्त्रं। यथा प्रकृतिः स्वरूपं परिवर्तते तथा तथा वस्त्रस्यापि आवश्यकता भवति। तर्हि भोजनं, वस्त्रम्, अथ तृतीयं वर्तते भवनम् आवासस्य कृते। एतेषां त्रयाणामपि महती अनिवार्यता जीवने वर्तते। यदि एतान् सन्दर्भान् पश्यामः चेत् चतुर्थक्रमे समागच्छति मानवाधिकारः। मानवाधिकाराणामपि तथैव आवश्यकता विद्यते यथा एतेषाम् आवश्यकता। किमर्थं? मानवाधिकाराः यदि न भवेयुश्चेत् कदाचित् एकस्य कर्मकरस्य वेतनमपि समयेन न समागच्छेत्। पूर्वं तु यथा स्थितिरासीत् यत् आजीवनं कर्मकराः स्वस्य शासकस्य गृहे एव तिष्ठन्ति स्म। गुलाम नाम्ना अस्माभिः श्रुतं वर्तते। ते तान् स्वगृहे स्थापयन्ति स्म, पुनः कार्याणि कारयन्ति स्म। ततः अनन्तरं यदा जनतान्त्रिकी प्रणालिः समागता, अत्र जनानां शासनं जनानां कृते यदा समागतं, तथा सर्वेभ्यः अधिकारः प्राप्तः यत् ते स्वकीयं कार्यं स्वयमेव कर्तुं शक्नुवन्ति। पुनः मानवाधिकारः यदा प्राप्तः तदा कार्यस्य कृते ते धनम् अथवा वेतनं स्वीकुर्वन्ति। ये केऽपि कर्मकराः सन्ति ते कर्मकराः सर्वकारीयाः भवेयुः अथवा स्ववित्तपोषितक्षेत्रे कार्यं कुर्युः। अर्थात् कस्यचित् मानवस्य, कस्यचित् अधिकारिणः, कस्यचित् व्यावसायिनः गृहे स्थित्वा कार्यं कुर्यात्। सः यदि कार्यं करोति चेत् यत् कार्यम् आचरति तन्निमित्तं तस्मै वेतनं दीयते। एकः जनः वर्तते यः अधिकः शिक्षितः नास्ति, तस्मै यत् कार्यं दीयते तदनुकूलं वेतनं तस्मै दीयते। अपरः यः शिक्षितः वर्तते, यः कुशलः वर्तते, इत्युक्ते तस्मिन् कौशलं वर्तते, कार्यसम्पादनस्य क्षमता वर्तते, योग्यता वर्तते चेत् तदनुकूलं तस्मै वेतनं दीयते। यदि मानवाधिकाराः न भवेयुः चेत् सर्वेषां कृते कदाचित् वेतनं समानं भवेत्। यः शिक्षितः वर्तते तस्य कृते अपि, यः अशिक्षितश्च वर्तते तस्य कृते अपि। मानवाधिकाराः एव वदन्ति यत् यस्य पार्श्वे यावती क्षमता वर्तते, यस्य पार्श्वे यावत् कौशलं वर्तते, तदनुकूलं वेतनं समयेन तस्मै दीयेत। यदि न भवति इत्थं चेत् सः न्यायालये गत्वा वक्तुं शक्नोति। सः यत् ग्रामस्य कृते ग्रामीणन्यायालयः वर्तते तत्रापि वक्तुं शक्नोति। नगरस्य कृते पुनः लघु लघु स्तरेषु ये न्यायालयाः सन्ति तेषु गत्वा सः वक्तुं पारयति। यदि अधिकाराः न भवेयुः चेत् तस्य कथनस्य अधिकारः अपि कदाचित् न विद्यते। तथैव बालसंरक्षणाधिकारः वर्तते। बालकेभ्यः प्राप्तं वर्तते लघुबालकेभ्यः कार्याणि न कारयितुं शक्यते। यतोहि 14 वर्षीयानां बालकानां कृते तद् कार्यस्य निषेधः वर्तते। तेषां शिक्षाव्यवस्थायाः, भोजनस्य, वस्त्रस्य सर्वाण्यपि, यथा भारतस्य परिप्रेक्ष्ये पश्यामः चेत् भारतसर्वकारः एव तेषां निर्वहणं करोति। इत्युक्ते भोजनमपि ददाति, वस्त्रमपि ददाति, पुस्तकमपि ददाति, शिक्षामपि ददाति। अतः तेभ्यः कार्याणि न कारयितुं शक्यते, यतोहि तेभ्यः बालकेभ्यः तादृशाः अधिकाराः प्राप्ताः सन्ति। यदि तेभ्यः ते अधिकाराः प्राप्ताः न भवेयुश्चेत् बहु अल्पमूल्येन जनाः बालकान् स्वस्वक्षेत्रेषु विविधव्यवसायेषु गृहेषु कार्यसञ्चालनार्थं स्थापयेयुः। अतः यदि तेभ्यः अधिकारः प्राप्तश्चेत् तथा न कर्तुं शक्यते। तदर्थं मानवाधिकाराणाम् आवश्यकता वर्तते। पुनः एकस्य दोषयुक्तस्य जनस्य जीवनं कदाचित् एकेनैव त्रुटिना समाप्तं भवेत्। वयं चर्चामपि कृतवन्तः यत् यथा यः कश्चन कार्यं करोति तदा त्रुटिः जायते एव। तथा न भवितुमर्हति यत् कश्चन कार्यारम्भः कुर्यात् अन्तिमं यावत् कदापि त्रुटिः भवेदेव न। इत्थं कदा भवितुमर्हति? यदा
सः जनः आत्मालोचनं करोति तदा कदाचित् त्रुटिः न दृश्येत, किन्तु अन्यः पश्यति चेत् तस्य दृष्टिः पृथक् भवति। सः यदि द्रक्ष्यति चेत् वक्तुं पारयति यत् अत्र त्रुटिः कृता। अतएव अत्र अधिकाराः यदि न सन्ति चेत् एकस्य जनस्य यदि कश्चन दोषः अपि आगच्छति चेत् अथवा कदाचित् दोषः न भवति, अन्ये जनाः तस्य उपरि दोषारोपणं कुर्वन्ति यत् अनेन मानवेन अनेन व्यक्तिना एतादृशः दोषः कृतः। मानवाधिकारः वर्तते तदा एव सः न्यायालये गत्वा वक्तुं शक्नोति, अथवा यस्मिन् अनुष्ठाने सः कार्यं करोति तद् अनुष्ठानमेव तं पृच्छति, भो भवतां कृते एतादृशस्य दोषस्य आरोपणं कृतं वर्तते, भवद्भिः कृतं न वा, तत्सन्दर्भे भवान् लिखतु, ददातु, शोकोज नोटिस् भवति, तद् लिखित्वा ते यच्छन्ति यत् मया एतत् कार्यं कृतं न वा, मम अत्र दोषः वर्तते न वा। यदि मानवाधिकाराः न भवेयुः चेत् साक्षात् तस्य उपरि पुनः समस्या आगच्छेत्, तस्य जीवनमपि समाप्तं भवेत्, तस्य वृत्तिरपि समाप्तं भवेत्। किन्तु मानवाधिकाराः सन्ति चेत् तेभ्यः एकवारम् अवसरः दीयते। कीदृशः अवसरः? यत् ते स्वकीयाम् अभिवृत्तिं लिखित्वा उक्त्वा प्रकटीकर्तुं शक्नुवन्ति, अथवा न्यायालये गत्वा अपि स्वस्य अधिकारस्य याचनां कर्तुं शक्नुवन्ति। पुनश्च न्यायालयानाम् आवश्यकता एव न भवति। यदि मानवाधिकाराणाम् आवश्यकता नास्ति चेत् न्यायालयस्य का आवश्यकता? अस्माभिः स्वयमेव यः बलयुक्तः वर्तते सः निर्बलं कदाचित् पीडयेत्, यतोहि न्यायालयस्य आवश्यकता एव नास्ति। न्यायालयाः तदर्थमेव सन्ति यत् सर्वेभ्यः मानवाधिकाराः प्राप्ताः सन्ति, तेषां मानवाधिकाराणां संरक्षणार्थमेव न्यायालयानां व्यवस्था वर्तते। यदि मानवाधिकाराणाम् आवश्यकता न भवेत् चेत् न्यायालयानामपि आवश्यकता कथमपि न भवेत्। अतः वयं वक्तुं पारयामः यत् एकस्य कर्मकरस्य जीवनस्य रक्षणार्थं, कर्मकरः इत्युक्ते सः सर्वकारीयः अधिकारी भवेत्, कर्मकरः भवेत्, अथवा स्वयं स्वक्षेत्रे एव कार्यं कुर्यात्, अथवा अन्यस्य व्यावसायिनः क्षेत्रे कार्यं कुर्यात्, सः कर्मकरः एव। तर्हि तस्य जीवनस्य संरक्षणार्थं, पुनः लघुबालकेभ्यः शिक्षाप्रदानार्थं अत्र एकस्य उल्लेखः कृतः। वस्तुतः सर्वेषु स्तरेषु एका बालिका वर्तते, तस्याः वयः 10 वर्षीयः वर्तते, तस्याः विवाहः अपि न कर्तुं शक्यते, यतोहि तस्यै मानवाधिकाराः प्राप्ताः सन्ति। कीदृशाः अधिकाराः? यावत् परिमितं सा 18 वर्षीया न भवेत् तावत् पर्यन्तं तस्याः विवाहस्य चर्चा न कर्तुं शक्यते। पुनरपि एकः बालकः एका बालिका च उभौ अपि यदा बालिकौ सञ्जातौ इत्युक्ते आत्मनः विषये ते निर्णयं स्वीकर्तुं शक्नुवन्ति, तदा तेभ्यः अधिकारः वर्तते यत् स्वेच्छया ते स्वस्य जीवनस्य विषये निर्णयं कर्तुं शक्नुवन्ति। इत्युक्ते तेभ्यः अधिकारः प्राप्तः वर्तते यत् गृहस्थाः जनाः बलेन तेषां विवाहः अथवा तेषां जीवने यत्किमपि आरोपितुं न शक्नुवन्ति। किमर्थं? तेभ्यः तादृशाः अधिकाराः प्राप्ताः सन्ति। पुनः त्रुटेः सुधारार्थम् इत्युक्ते तदेव पूर्वमपि अस्माभिः चर्चा कृता। कार्यारम्भः कृतः, त्रुटिः भविष्यति, पुनः यदि तत् ध्यात्वा अग्रे कार्यमेव न कुर्मः चेत् समस्याः आपतन्ति। अतः त्रुटेः सम्मार्जनार्थम् अपि मानवाधिकाराणाम् आवश्यकता वर्तते। इत्थं सर्वेषु अपि मानवेषु समानतायाः स्थापनार्थं मानवाधिकाराणां महती आवश्यकता विद्यते। यदि मानवाधिकाराः न भवेयुः चेत् कदाचित् एतेषाम् उपर्युक्तानाम् आवश्यकता एव न भवेत्। अस्माभिः ह्यः अपि मानवाधिकाराणां सम्प्रत्ययस्य विषये परिचर्चा कृता, अद्यापि आवश्यकतानां विषये परिचर्चा कृता। अधुना भवद्भिः सर्वैरपि अध्येतृभिः मानवाधिकारस्य स्वरूपस्य विषये एकपृष्ठात्मकः लेखः लेखनीयः। स च लेखः
श्वः इत्युक्ते 24 दिनाङ्कं यावत् 12 वादनं यावत् ईमेल् सङ्केते प्रेषयन्तु। तद् सूचनामाध्यमेन अहं लिखामि। अधुना एतस्य विषये अवधेयं यत् श्रुत्वा पठित्वा अन्येभ्यः अपि ग्रन्थेभ्यः सन्दर्भान् स्वीकृत्य मानवाधिकारस्य स्वरूपस्य विषये एकपृष्ठात्मकः लेखः लेखनीयः। अस्तु, अधुना अत्रैव एषा परिचर्चा समाप्यते। श्वः पुनः अग्रिमबिन्दोः सन्दर्भे अस्माभिः परिचर्चा करिष्यते। भवतां कापि जिज्ञासा भवति, कश्चन प्रश्नः भवति चेत् भवन्तः कमेण्ट् बाक्स् मध्ये लिखित्वा प्रेषयन्तु। अग्रिमपर्याये यदा अग्रिमकालांशे नूतनविषयस्य परिचर्चा करिष्यते, तस्मात् प्राक् भवतां जिज्ञासानां सन्दर्भे अपि विचारः करिष्यते। तदनन्तरम् अग्रिमपाठे पुनः प्रविशामः। अस्तु, धन्यवादः सर्वेभ्यः।